श्री गणेशाय नमः। अथ श्री संकटनाशन गणपति स्तोत्रम्। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासां स्मरेरं नित्यमायः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिगाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवम भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धकरं पदम्। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षड्विर्मासे फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा फलं लभेत् तस्य विद्या भवेत् सर्वः गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकटनाशनम्